53rd दशकम् अतीत्य बाल्यं जगतां पते त्वम् उपेत्य पौगण्ड वयो मनोज्ञम् उपेक्ष्य वत्सा वनम् उत्सवेन प्रावर्तथा गोगण पालनायाम् उपक्रमस्य अनुगुणैव सेह्यं मरुत्पुराधीश तव प्रवृत्तिः गोत्रापरित्राण कृते अवतीर्णः तदेव देव आरभतास्तदा यत् कदापि रामेण समं वनान्ते वनश्रियं वीक्ष्य चरन् सुखेन श्रीरामनाम्नः स्वसखस्य वाचा मोदादगा धेनुककाननं त्वम् उत्तालताली निवहे त्वदुक्तया बलेन दूते अथ बलेन दोर्भ्यां मृदुः करश्चाभ्यपतत् पुरस्तात् फलोत्करो धेनुकदानवोऽपि समुद्यतो धेनुकपालने अहं कथं वधं धैनुकम् अद्य कुर्वे इतीव मत्वा ध्रुवम् अग्रजेन सौरौघयोद्धारम् अजीघनः त्वम् तदीयभृत्यान् अपि जम्बुगत्वे नोपागतान् अग्रज संयुतः त्वम् जम्बूफलानीव तदा निरास्थः तालेषु खेलन् भगवान् निरास्थः विनिघ्नति त्वयि अथ जम्बुकौघं सनामकत्वात् वरुणः तदानीं भयाकुलो जम्बुक नामधेयं श्रुतिप्रसिद्धं व्यधितेति मन्ये तवावतारस्य फलं मुरारेः सञ्जातम् अद्येति सुरैः नुतः त्वं सत्यं फलं जातम् इहेतिहासे बालैः समं तालफलानि अभुङ्क्तः मधुद्रवश्रुन्ति बृहन्ति तानि फलानि मेदोभर भ्रन्ति भुक्त्वा तृप्तैश्च तृप्तैः भवनं फलौघं वहद्भिः आगाः खलु बालकैः त्वम् हतो हतो धेनुक इत्युपेत्य फलानि अदद्भिः मधुराणि लोकैः जयेति जीवेति नुतो विभो त्वं मरुत्पुराधीश्वर पाहि रोगात्। 54th दशकम् त्वत्सेवोत्कः सौभरिर्नाम पूर्वं कालिन्द्यन्तः द्वादशाब्दं तपस्या मीनव्राते स्नेहवान् भोगलोले ताक्ष्यं साक्षात् ऐक्षदाग्रे कदाचित् त्वद्वाहं तं सक्षुधं त्रिक्षसूनुं मीनं कञ्चित्
जक्षदं लक्षयन् सः तप्तश्चित्ते शप्तवान् अत्र चेत् त्वं जन्तून् भोक्ता जीवितं चापि मोक्ता तस्मिन् काले कालयः क्ष्वेलदर्पहते सर्पारातेः कल्पितं भागमश्ना तेन क्रोधात् त्वत्पदाम्भोजभाजा पक्षक्षिप्तः तद्दुरापं पयो अगाते घोरे तस्मिन् सूरजानीरवहसे तीरे वृक्षा वीक्षताः क्ष्वेलवेगात् पक्षिव्राताः पेतुरभ्रे पतन्तः कारुण्यार्द्रं त्वन्मनस्तेन जातम् काले तस्मिन् एकदा क्षीरपाणिं भुक्त्वा याते यामुनं काननातं त्वय्युद्धाम ग्रीष्म भीष्मोष्मतप्ताः गोपाल व्यापिबन् क्ष्वेलतोऽयम् नश्य जीवान् विच्युतान् क्ष्मातलेहिताः विश्वान् पश्यन् अच्युतत्वं दयाद्रः प्राप्योपाल्तं जीवयाम् आसितद्राक् पीयूषाम्भो वर्षिभिः श्रीकटाक्षैः किं किं जातो हर्षवर्षातिरेकः सर्वाङ्गेषु इत्युत्थिता गोपसङ्घाः दृष्ट्वा अग्रे त्वां त्वत्कृतं तद्विदन्तः त्वामालिङ्गं दृष्टनानाप्रभावाः गावश्चैवं लब्धजीवाः क्षणेन स्फीतानन्दाः त्वां च दृष्ट्वा पुरस्तात् द्रागाबभ्रुः सर्वतो हर्षबाष्पं व्यामुञ्चन्त्यो मन्दम् उद्यल्लिनादाः रोमाञ्चोऽयं सर्वतो नः शरीरे भूयस्यान्तः काचित् आनन्दमूर्च्छा आश्चर्योऽयं क्ष्वेलवेगो मुकुन्दः इत्युक्तो गोपैः नन्दितो वन्दितो अभूः एवं भक्तान् मुक्तजीवानपि त्वं मुग्धापाङ्गैः अस्तरोगाल्तनोषि तादृग्भूत स्फीत कारुण्यभूमा रोगात्पाया वायुगेहाधिनाथ